हरि ओम सहस्रशीरेखा पुरुषः सहस्राक्षः सहस्रपाद स भूमिगुं सर्वदशपृथवात्यतिष्ठदशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृततवस्ये सानो यदनेन तिरोहति हेतावानस्य महिमातो ज्यायाश्च पुरुषः पादोऽस्य विषवा भूतानि त्रिपादस्य मृतं देवे त्रिपादोर्ध्व उदयितपुरुषः पादोऽस्येहां भवद पुनः ततो विखवं व्यकरामतशासनानशने अभि ततो विराडजायत विराजो अधिपुरुषः स जातो अत्यर्च्यत पश्चाद् भूमिमथो पुरः तस्मादग्न्या सर्वभूताः समृतं पृखदाज्यामं पशुस्ताश्चकरे वायव्यानारण्यं ग्राम्याश्च जे तस्माद्यग्न्या सर्वभूतरिचः सामानि जगनीरे छन्दागुंसे जगनीरे तस्माद्यजुस्तस्मादजायत तस्माद्दशवा अजायन्त जेके शोभयादतः गावो जग्नीरे तस्मात्तस्माज्जाता अजावयः तां जग्न्यां बर्हिर्खे प्रोक्षान्नपुरुषन् जातमगरतः तेन देवा अयजन्त सान्ध्य ऋखयश्च जदपुरुषां व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमुरुपाद उच्येते ब्राह्मणोऽस्य मुखमासीद् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्याः पदभ्याङ्गुं शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शेषडोर्द्यौः समावर्तत पद्भ्यां भूमिर्दिशः सरोतरा तथा लोकान् अकल्पयन् यत्पुरुषेण हविखा देवा जग्नियामत नवतं वसन्तोऽस्यासेदाज्याङ्घ्रिखम इदमः शरद्धवेः सप्तास्यासन्नपरिधयस्त्रीः सप्तसमिधः कृताः
देवा जदग्नियन्तन्नवानाम् अवधनान्नपुरुखां पशुम् जगनेन जग्नियामयजन्त देवास्तानि धर्मा प्रथमान्यसन्नं तेहनाकमहिमानः सचन्त जतर पूर्वे साध्याः सन्ति देवाः अदभियः संवृतः पृथिव्यै रसाच्च विषवकर्मणः समवर्ततागरे तस्य त्वष्टा विदधद्रूपमेति तन्मर्तस्य देवत्वमाजानमगरे वेदामेतं पुरुखं महान्तमादित्यवर्णन्तमसः परस्तात् तमेव विदितवाति मृत्युमेति नान्यः पन्था विद्यते अनायं प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा बीजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्थुर्भुवनानि विशवा जो देवेभ्य आतपतिजो देवानां पुरोहितः पूर्वजो देवेभ्यो जातो नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तो देवा अगरे तदब्रुवन् जस्तवैवं ब्राह्मणो विद्यात् तस्य देवा असान्वासे श्रेष्ठ ते लक्ष्मीश्च पत्न्यान् बहुरात्रिं पार्श्वे नक्षत्राणि रूपमस्विनौ व्यात्तम् ईषडन्निखाडमुम् ईखाड सर्वलोकम् ईखाडः हरिः ॐ। जय श्री राम।